नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः वादिप्रकरणपाठे अद्य 12अधिकद्विशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे डूपचष्पाके इति धातुपर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे शच संवाये इत्याद्यारभ्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। तत्र प्रथमो धातुः वर्तते शच, शोपदेशः वर्तते। धात्वादेः शः सः इति मूर्धन्यस्य स्थाने दन्त्यसकारादेशो भवति। सच धातुः अस्ति। कस्मिन् अर्थे? समवाये अर्थे। समवायः समूहोऽपि भवति। समवेतायुयुत्सवः, समवेताः एकत्रिताः, समूहीभूताः। किञ्च समवायः सम्बन्धोऽपि भवति। शास्त्रे सम्बन्धविशेषः, लोके सम्बन्धसामान्यम्। एषु अर्थेषु अयं धातुः वर्तते। सच धातोः लटितिपि शपि कार्यविशेषो नास्ति। स्वरित्यत्वात् उभयपदी वर्तते। परस्मैपदे लटि रूपाणि सचति सचतः सचन्ति, सचसि सचतः सचत, सचामि सचावः सचामः। आत्मनेपदे सचते सचेते सचन्ते, सचसे सचेथे सचद्वे, सचे सचावहे सचामहे। एकैकं रूपं द्वयोः पदयोः लिखितं वर्तते, सचति सचते इति। लिटि परस्मैपदे ससाच सेचतुः सेचुः, सेचिथ सेचथुः सेच, ससाच ससच सेचिव सेचिम। आत्मनेपदे सेचे सेचाते सेचिरे, सेचिषे सेचाथे सेचिद्वे, सेचे सेचिवहे सेचिमहे। अयं धातुः सेट् वर्तते। अनिट् नास्ति। अनुदात्तकारिकासु अस्य पाठो नास्ति। पच मुच रिच वच विच सिच एषु अयं न पठितः। अतः लुटि लिटि इत्यादौ तासादेः इडागमो भवति। लुटि रूपाणि भवन्ति सचिता सचितारौ सचितारः, सचितासि सचितास्थः सचितास्थ, सचितास्मि सचितास्वः सचितास्मः। आत्मनेपदे सचिता सचितारौ सचितारः, सचितासे सचितासाथे सचिताद्वे, सचिताहे सचितास्वहे सचितास्महे। लोटि सचतु सचतात् सचतां सचन्तु, सच सचतात् सचतं सचत, सचानि सचाव सचाम। आत्मनेपदे सचतां सचेतां सचन्तां, सचस्व सचेतां सचध्वं, सचै सचावहै सचामहै। अस्य धातोः सेट्कत्वं दर्शयितुं लुटि लिटि च एकैकं रूपं लिखितं वर्तते। सचिता शचिष्यते इति। अग्रे लुटि लिटि द्वयोः लकारयोः एकैकं रूपं। लुटि सचिता, लिटि सचिष्यते। अग्रे लङि लकारे लोटः रूपाणि उक्तानि। लिटि लकारे रूपाणि नोक्तानि, लोटि लकारे उक्तानि।
तर्हि लृटि लकारेपि वदन्तु। लृटि लकारे परस्मैपदे सचिष्यति, सचिष्यतः, सचिष्यन्ति, सचिष्यसि, सचिष्यथ, सचिष्यथ, सचिष्यामि, सचिष्यावः, सचिष्यामः। आत्मनेपदे सचिष्यते, सचिष्येते, सचिष्यन्ते, सचिष्यसे, सचिष्येते, सचिष्यध्वे, सचिष्ये, सचिष्यावहे, सचिष्यामहे। लोटी उक्तानि। लङि परस्मैपदे असचत, असचताम, असचन, असचः, असचतम, असचत, असचम, असचाव, असचाम। आत्मनेपदे असचत, असचेताम, असचन्त, असचथाः, असचेथाम, असचध्वम, असचे, असचावहि, असचामहि। विधिलिंगी परस्मैपदे सचेत, सचेताम, सचेयुः, सचेः, सचेतम, सचेत, सचेयम, सचेव, सचेम। आत्मनेपदे सचेत, सचेयाताम, सचेरन्, सचेथाः, सचेयाताम, सचेध्वम, सचेय, सचेवहि, सचेमहि। लुङि लकारे लुङि लकारे हलादि लक्षण वृद्धेः नेति इति निषेधे पुनः अतो हलादेर लघोः इत्यनेन लघोः अकारस्य वृद्धिः विकल्पे न भवति। अतः परस्मैपदे रूपद्वयं भविष्यति, वृद्धिपक्षे वृद्ध्यभावपक्षे च। प्रथमं परस्मैपदे वृद्धिपक्षे रूपाणि वदन्तु। असाचीत, असाचिष्टाम, असाचिषुः, असाचीः, असाचिष्टम, असाचिष्ट, असाचिषम, असाचिष्व, असाचिस्म। वृद्ध्यभावे असचित, असचिष्टाम, असाचिषुः, असचीः, असचिष्टम, असचिष्ट, असचिषम, असचिष्व, असचिस्म। आत्मनेपदे असचिष्ट, असचिषाताम, असचिषत, असचिष्ठाः, असचिषाथाम, असचिध्वम, असचिध्वम, असचिषि, असचिष्वहि, असचिष्महि। लृङि परस्मैपदे असचिष्यत, असचिष्यताम, असचिष्यन्, असचिष्यः, असचिष्यतम, असचिष्यत, असचिष्यम, असचिष्याव, असचिष्याम। आत्मनेपदे असचिष्यत, असचिष्येताम, असचिष्यन्त, असचिष्यथाः, असचिष्येताम, असचिष्यध्वम, असचिष्ये, असचिष्यावहि, असचिष्यामहि। अग्रे अस्ति भज सेवायां। भज गोविंदम, भज गोविंदम, गोविंदम भज मूढ़मते भज। लोटी मध्यम पुरुषैक वचने भज इति रूपम भजति, हरिम भजति, भजति अस्यैव धातोः रूपम। स्वरितेत वर्तते उभयपदी। लटि परस्मैपदे भजति, भजतः, भजन्ति, भजसि, भजथः, भजथ, भजामि, भजावः, भजामः। आत्मनेपदे भजते, भजेते, भजन्ते, भजसे, भजेते, भजध्वे, भजे, भजावहे, भजामहे। स्तोत्रेषु बाहुल्येन प्रयोगाः दृश्यन्ते। भजामि, भजे इत्यादीनि रूपाणि। लिटि लकारे अतः एक हल मध्ये आदेशादेर लिटि इति सूत्रेण एत्वाभ्यासलोपयोः अप्राप्तेः तेन सूत्रेण एत्वाभ्यासलोपो न प्राप्नुतः। कथम्? अत्र अभ्यासे भकारस्य जस्त्वं बकारादेशो भवति। वैरूप्यसम्पादकः आदेशः अस्ति। वैरूप्यसम्पादकादेशादित्वात् अतः एक हल मध्ये इति सूत्रेण अप्राप्ते एत्वाभ्यासलोपे एत्वाभ्यासलोपार्थम अन्यत् सूत्रम विहितमस्ति।
किमस्ति तत् सूत्रं वदन्तु केन सूत्रेण अत्र हेत्वाभ्यासलोपौ भवतः स्मर्यताम् त्रिफलभजत्रपश्च सूत्रमागतम् अस्ति पूर्वं तत्र भज धातोः पाठः वर्तते तो भज धातोः किति लिटि विषये सेटि थलि च विकल्पेन हेत्वाभ्यासलोपौ तु नित्यं भवति परन्तु अस्य धातोः थलि इडागमः विकल्पेन भवति। अयं धातुः अनिट् वर्तते। अनिट् कारिकासु अस्य पाठः अस्ति प्रच्छ त्यज निजिर भजः भंज भुज भ्रष्ट मत्स्य यज युज रुज रंज बिजिर स्वंजी सृजा तृतीयः धातुः अस्ति भज धातुः। अनिट्त्वात् लिटि क्रादिनियमेन प्राप्तस्य इडागमस्य थलि भारद्वाज नियमेन विकल्पो भवति। इडागम पक्षे हेत्वाभ्यास लोपो भवतः इडागमाभाव पक्षे न भवतः। अतः लिटि रूपाणि भवन्ति परस्मैपदे बभाज भेजतुः भेजुः भेजिथ बभक्थ भेजथुः भेज बभाज बभज भेजिव भेजिम। हेत्वाभ्यास लोपयोरभावे बभज थ जकारस्य चुत्वं कुत्वं चोहुकुः इति जकारस्य कुत्वं गकारः गकारस्य खरिच इति चर्त्वं ककारः अतः बभक्थ इति रूपं भवति। परस्मैपदे रूपाणि उक्तानि लिटि आत्मनेपदे रूपाणि वक्तव्यानि तत्र तु सर्वे प्रत्ययाः कितः सन्ति सर्वत्रैव हेत्वाभ्यास लोपौ भवतः। भेजे भेजाते भेजिरे भेजिषे भेजाथे भेजिद्वे भेजे भेजिवहे भेजिमहे। तत् हेत्वाभ्यास लोपं स्मारयितुं लिटि रूपाणि कानिचन उक्तानि बभाज भेजतु भेजुः प्रथम पुरुषे त्रिषु वचनेषु भेजिथ बभक्त इडागम विकल्पेन इडागम पक्षे हेत्वाभ्यास लोपौ इडागमा भावे हेत्वाभ्यास लोपयोः अभावः इति स्मारयति। अग्रे धातोः अनिट्त्वात् लुटि लकारे तासः इडागम निषेधे भजः जकारस्य कुत्वं चोकुः गकारस्य चर्त्वं ककारः रूपाणि भवन्ति। भक्ता भक्तारौ भक्तारः भक्तासि भक्तास्थः भक्तास्थ भक्तास्मि भक्तास्मः भक्तास्मः परस्मैपदे। एवमेव आत्मनेपदे भक्ता भक्तारौ भक्तारः भक्तासे भक्तासाथे भक्ताद्वे भक्ताहे भक्तास्महे भक्तास्महे। लिटि स्यस्य इडागम निषेधे भज स्यति जकारस्य चोहुकुः कुत्वे गकारे गकारस्य खरिच चर्त्वे ककारे ककारात् परस्य स्य प्रत्ययावयव सकारस्य मूर्धन्यादेशे कषयोः योगे क्ष इति रूपे जायमाने रूपाणि भवन्ति परस्मैपदे भक्ष्यति भक्ष्यतः भक्ष्यन्ति भक्ष्यसि भक्ष्यतः भक्ष्यथ भक्ष्यामि भक्ष्यावः भक्ष्यामः। भक्ष इति स्वरूपं दृष्ट्वा भक्षणम् अर्थं न मन्यन्ताम्। भक्षणम् अर्थः नास्ति भजनं सेवनम् अर्थः अस्ति। भक्ष्यति अर्थात् सेविष्यते सेविष्यते। दृटि लकारे रूपाणि उक्तानि अग्रे लोटि परस्मैपदे भजतु भजतात् भजतां भजन्तु भज भजतात् भजतं भजत भजानि भजाव भजाम। आत्मनेपदे भजतां भजेतां भजन्तां भजस्व भजेतां भजध्वं भजै भजावहै भजामहै। लङि परस्मैपदे अभजत अभजताम् अभजन अभजः अभजतम् अभजत अभजम अभजाव अभजाम। आत्मनेपदे अभजत अभजेताम् अभजन्त
अभजथाः अभजेथाम् अभजध्वम् अभजे अभजावहि अभजामहि। विधिलिंगी परस्मैपदे भजेत भजेताम भजेयुः भजेः भजेतम भजेत भजेयम भजेव भजेम। आत्मनेपदे भजेत भजेयाताम भजेरन् भजेथा भजेयाताम भजेध्वं भजेय भजेवहि भजेमहि। लुङि धातुः अनिट् वर्तते, सिचः इडागम निषेधो भविष्यति। ततः भज धातोः उपधाभूतस्य अकारस्य हलन्तलक्षणा वृद्धिर्भवति। भज इत्यस्य भाज इति रूपं जायते। अभाज स इ त एवं रूपम् अस्ति। तत्र जकारस्य कुत्वं गकारः, गकारस्य चर्त्वं ककारः, ककारात् परस्य सकारस्य षत्वं, कषयोः योगे क्ष इति रूपं। यत्र यत्र स्विच् वर्तते तत्र तत्र क्ष इति प्रयोगः भवति। यत्र यत्र सिचो लोपः तत्र जकारस्य कुत्व चर्त्वयोः सतोः ककाररूपं जायते। तेन लुङि परस्मैपदे रूपाणि भवन्ति। अभाक्षीत् अभाक्ताम् अभाक्षुः अभाक्षीः अभाक्तम् अभाक्त अभाक्षम् अभाक्ष्व अभाक्ष्म। एवमेव आत्मनेपदे अभक्त अभक्षाताम् अभक्षत अभक्ताः अभक्षाताम् अभग्ध्वम् अभक्षि अभक्ष्वहि अभक्ष्महि। लृङि परस्मैपदे अभक्ष्यत अभक्ष्यताम् अभक्ष्यन् अभक्ष्यः अभक्ष्यतम् अभक्ष्यत अभक्ष्यम् अभक्ष्याव अभक्ष्याम। आत्मनेपदे अभक्ष्यत अभक्ष्येताम् अभक्ष्यन्त अभक्ष्यथाः अभक्ष्येताम् अभक्ष्यध्वम् अभक्ष्ये अभक्ष्यावहि अभक्ष्यामहि। भक्ष्यति भक्ष्यते इति लिटः रूपद्वयम् उक्तं द्वयोः पदयोः। लुङि अभाक्षीत् अभक्त अभक्षाताम् अभक्षत अभक्ताः इति पञ्चरूपाणि उक्तानि। अभाक्षीत् इति परस्मैपदे, अभक्त अभक्षाताम् अभक्षत इति आत्मनेपदे प्रथम पुरुषे त्रिषु वचनेषु, अभक्ताः इति मध्यम पुरुषैकवचने। अन्यानि रूपाणि स्वयं ऊहनीयानि इति मत्वा त्यक्तानि। अग्रे वर्तते रंजरागे। रागे अर्थे रंजने अर्थे रजधातुः वर्तते। रंजधातुः रंजधातोः उपधायाः नकारस्य शपि परे लोपो भवति। केन सूत्रेण भवति वदन्तु? शपि परे रंजधातोः नकारस्य लोपः केन सूत्रेण क्रियते? रंजेश्च दंश संज स्वंजाम शपि तदनन्तरम् अस्ति रंजेश्च। शपि परे रंजधातोः नकारस्य लोपो भवति। शपि परे अनिजिताम् इति लोपः न प्राप्तः अस्ति। कितिङिति भवति तेन। शपः पित्वात् ङित्वं नास्ति। लटि लकारे नकार लोपे कृते परस्मैपदे रूपाणि भवन्ति। रजति रजतः रजन्ति रजसि रजथः रजथ रजामि रजावः रजामः। आत्मनेपदे रजते रजेते रजन्ते रजसे रजेते रजध्वे रजे रजावहे रजामहे। रंज इत्यत्र नकार जकारयोः संयोगः वर्तते। संयोगात् परत्वात् लिटः कित्वं न भवति। कित्वा भावे अनिजिताम् इति नकार लोपोपि न भवति। शप नास्ति, अतः रंजेश्च इत्यपि नकार लोपो न भवति। अतः लिटि नकारः श्रूयते। तेन अस्य धातोः लिटि लकारे रूपाणि भवन्ति। परस्मैपदे ररंज ररंजतुः ररंजुः। अयमपि धातुः अनिट् वर्तते। जकारान्तेषु अस्य पाठः अस्ति।
त्यज निजिर भजा भंज भुज भ्रष्ट मस्त यज युज रुज रंज विजिर स्वंजी सृजा। अनिट वर्तते अनिट्वात् लिटि क्रादि नियमेन इडागमः प्राप्तः खलि भारद्वाज नियमेन विकल्पेन भवति। तो इडागम पक्षे रूपम भवति ररंजिथ इडागमा भावे ररंज थ जकारस्य कुत्वम गकारः गकारस्य चर्त्वम ककारः यह नकारस्य स्थाने अनुस्वार परसवर्णेन पूर्वम यकारः आसीत् तस्य तु जकार निवृत्तौ निवृत्तिर्जाता। अब इदानीं ककारे परे नकारस्य अनुस्वारे परसवर्णे नकारः इति रूपं जायते तेन किं रूपं भवति ररङ्क्थ तद् रूपं लिखितं स्यात्। लिखितम् अस्ति नहीं लिटः रूपं न लिखितं भवतु। ररंजिथ ररङ्क्थ ररंजथु ररंज ररंज ररंजिव ररंजिम। आत्मनेपदे ररंजे ररंजाते ररंजिरे ररंजिषे ररंजाते ररंजिद्वे ररंजे ररंजिवहे ररंजिमहे। लुटि अनित्वात् तासः इडागम निषेध है जकारस्य पूर्ववत् कुत्वे गकारस्य चत्वे ककारे नकार स्थानिक यकारस्य अनुस्वार परसवर्ण संपन्नस्य यकारस्य निवृत्तौ पुनः अनुस्वार परसवर्णयोः नकारादेशः। अतः रूपं भवति रङ्क्ता रङ्क्तारौ रङ्क्तारः रङ्क्तासि रङ्क्तास्थः रङ्क्तास्थः रङ्क्तास्मि रङ्क्तास्वः रङ्क्तास्मः। आत्मनेपदे रङ्क्ता रङ्क्तारौ रङ्क्तारः रङ्क्तासे रङ्क्तासाते रङ्क्ताद्वे रङ्क्ताहे रङ्क्तास्वहे रङ्क्तास्महे। लिटि परस्मैपदे रङ्क्ष्यति रङ्क्ष्यतः रङ्क्ष्यन्ति रङ्क्ष्यसि रङ्क्ष्यतः रङ्क्ष्यतः रङ्क्ष्यामि रङ्क्ष्यावः रङ्क्ष्यामः। आत्मनेपदे रङ्क्ष्यते रङ्क्ष्येते रङ्क्ष्यन्ते रङ्क्ष्यसे रङ्क्ष्येते रङ्क्ष्यद्वे रङ्क्ष्ये रङ्क्ष्यावहे रङ्क्ष्यामहे। लोटि परस्मैपदे रजतु रजतात् रजतां रजन्तु रज रजतात् रजतं रजत रजानि रजाव रजाम। आत्मनेपदे रजतां रजेतां रजन्तां रजस्व रजेतां रजध्वं रजै रजावहै रजामहै। लङि परस्मैपदे अरजत अरजताम अरजन अरजः अरजतम अरजत अरजम अरजाव अरजाम। आत्मनेपदे अरजत अरजेताम अरजन्त अरजथा अरजेताम अरजध्वम अरजे अरजावहि अरजामहि। विधिलिंगि रजेत रजेताम रजेयुः रजेह रजेतम रजेत रजेयम रजेव रजेम। आशीर विधिलिंगि आत्मनेपदे रजेत रजेयाताम रजेरन रजेता रजेयाताम रजेध्वम रजेय रजेवहि रजेमहि। आशीर्लिंगि यासुटः कित्वात् नकार लोपो भवति अनुजितां हल उपधाया किंगिति इत्यनेन। अतः रूपं भवति परस्मैपदे रज्यात् रज्यास्तां रज्यासु रज्याः रज्यास्तं रज्यास्त रज्यासं रज्यास्व रज्यास्म। आत्मनेपदे रङ्क्षिष्ट रङ्क्षीयास्तां रङ्क्षीरन् रङ्क्षिष्ठाः रङ्क्षीयास्तां रङ्क्षिध्वं रङ्क्षीय रङ्क्षिवहि रङ्क्षिमहि। लुङि परस्मैपदे अलन्तलक्षणायां वृद्धौ अराङ्क्षित अराङ्क्ताम् अराङ्क्षुः अराङ्क्षीः अराङ्क्तम् अराङ्क्त अराङ्क्षम् अराङ्क्ष्व अराङ्क्ष्म। आत्मनेपदे अरङ्क्त अरङ्क्षाताम् अरङ्क्षत अरङ्क्थाः अरङ्क्षाताम् अरङ्ध्वम् अरङ्क्षि अरङ्क्ष्वहि अरङ्क्ष्महि। लृङि परस्मैपदे अरङ्क्षत अरङ्क्ष्यताम् अरङ्क्ष्यन् अरङ्क्ष्यः अरङ्क्ष्यतम् अरङ्क्ष्यत अरङ्क्ष्यम् अरङ्क्ष्याव अरङ्क्ष्याम। आत्मनेपदे अरङ्क्ष्यत अरङ्क्ष्येताम् अरङ्क्ष्यन्त अरङ्क्ष्यथाः अरङ्क्ष्येताम् अरङ्क्ष्यध्वम् अरङ्क्ष्ये अरङ्क्ष्यावहि अरङ्क्ष्यामहि। एवं त्रयाणां धातूनां रूपाणि उक्तानि। भवतु अत्रैव पाठविरामः। ओम शांति शांति शांति।